ओम नमो भगवते वासुदेवाय। श्रीमद्भागवतम् प्रथमस्कंधम् रण्डामध्यायम् व्यास उवाच। इति संप्रश्न संहृष्टो विप्राणां रौमहर्षणिः प्रतिपूज्य वचस्तेषां प्रवक्तुमुपचक्रमे। सूत उवाच यं प्रव्रजन्तमनुपेतमपेतकृत्यं द्वैपायनो विरहकातर आजुहाव पुत्रेति तन्मयतया तरवोभिने दुस्तं सर्वभूतहृदयं मुनिमानतोऽस्मि। यस्वानुभावमखिल श्रुतिसारमेकम् अध्यात्मदीपमतितितीर्षता तमोऽन्धं संसारीणां करुणयाः पुराणगुह्यं तं व्याससूनुमुपयामि गुरुं मुनीनां। नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। मुनय साधु पृष्टोऽहं भवद्भिर्लोकमङ्गलं यत्कृत कृष्ण संप्रश्नो येनात्मा सुप्रसीदति। स वै पुंसां परो धर्मो यतो भक्तिरधोक्षजे अहैतुक्य प्रतिहता ययात्मा संप्रसीदति। वासुदेवे भगवति भक्तियोग प्रयोजितः जनयत्याशु वैराग्यं ज्ञानं यत्तदहैतुकम्। धर्मः स्वनुष्ठितः पुंसां विश्वक्सेन कथासु यः नोत्पादयेद्यदि रतिं श्रम येव हि केवलम्। धर्मस्य ह्यापवर्ग्यस्य नार्धोर्धायोपकल्पते नार्धस्य धर्मैकान्तस्य कामो लाभाय हि स्मृतः। कामस्य नेन्द्रियप्रीतिर्लाभो जीवेत यावता जीवस्य तत्त्वजिज्ञासा नार्धो यश्चेह कर्मभिः। वदन्ति तत्तत्त्वविदस्तत्त्वं यज्ञानमद्वयम् ब्रह्मेति परमात्मेति
भगवानिति शब्द्यते तच्छ्रद्दधाना मुनयो ज्ञान वैराग्ययुक्तया पश्यन्त्यात्मनि चात्मानं भक्त्या श्रुतगृहीतया। अतः पुंभिर्द्विजश्रेष्ठा वर्णाश्रम विभागशः स्वनुष्ठितस्य धर्मस्य संसिद्धिर्हरितोषणम्। तस्मात् एकेन मनसा भगवान् सत्वदां पतिः श्रोतव्यः कीर्तितव्यश्च ध्येयः पूज्यश्च नित्यदा। यदनुध्यासिना युक्ताः कर्म ग्रन्थिनिबन्धनं छिन्दन्ति को विदास्तस्य को न कुर्यात् कथारतिम्। शुश्रूषोः श्रद्धधानस्य वासुदेवकधारुचिः स्यान्महत्सेवया विप्राः पुण्यतीर्थनिषेवणात्। शृण्वतां स्वकथां कृष्णः पुण्यश्रवणकीर्तनः हृद्यन्तस्थो ह्यभद्राणि विधुनोति सुहृत् सताम्। नष्टप्रायेष्वभद्रेषु नित्यं भगवत सेवया भगवत्युत्तमश्लोके भक्तिर्भवति नैष्ठिकी। तदा रजस्तमो भावः कामलोभादयश्च ये चेत एदैरनाविद्धं स्थितं सत्त्वे प्रसीदति। एवं प्रसन्नमनसो भगवद्भक्तियोगतः भगवत्तत्त्वविज्ञानं मुक्तसङ्गस्य जायते। भिद्यते हृदयग्रन्थिश्छिन्द्यन्ते सर्वसंशयाः क्षीयन्ते चास्य कर्माणि दृष्ट एवात्मनीश्वरे। अतो वै कवयो नित्यं भक्तिं परमया मुदा वासुदेवे भगवति कुर्वन्द्यात्मप्रसादनीम्। सत्त्वं रजस्तम इति प्रकृतेर्गुणास्तैर्युक्तः परः पुरुष एक इहास्य धत्ते स्थित्यादये हरिविरिञ्जिहरेति संज्ञाः श्रेयांसि तत्र खलु सत्त्वतनोर्नृणां स्युः। पार्थिवा दारुणो
धूमस्तस्मादग्निस्त्रयीमयः तमसस्तु रजस्तस्मात् सत्वं यद् ब्रह्मदर्शनम् भेजिरे मुनयोधाग्रे भगवन्तमधोक्षजम् सत्वं विशुद्धं क्षेमाय कल्पन्ते येनु तानि ह मुमुक्षवो घोररूपान् हित्वा भूतपतिनाथ नारायणकलाः शान्ता भजन्ति ह्यनसूयवः रजस्तमप्रकृतयः सामशीला भजन्ति वै पितृभूतप्रजेशादीन् श्रियैश्वर्यप्रजेप्सवः वासुदेवपरा वेदा वासुदेवपरा मघः वासुदेवपरा योगः वासुदेवपरः क्रियः वासुदेवपरं ज्ञानं वासुदेवपरं तपः वासुदेवपरो धर्मो वासुदेवपरा गतिः स एवेदं ससर्जाग्रे भगवानात्ममायया सदसद्रूपया चासौ गुणमय्या गुणो विभुः तया विलसितेष्वेषु गुणेषु गुणवानिव अन्तःप्रविष्ट आभाति विज्ञानेन विजृम्भितः यथा ह्यवहितो वह्निर्दारुष्वेकः स्वयोनिषु नानेव भाति विश्वात्मा भूतेषु च तथा पुमान् असौ गुणमयैर्भावैर्भूतसूक्ष्मेन्द्रियात्मभिः स्वनिर्मितेषु निर्विष्टो भुङ्क्ते भूतेषु तद्गुणान् भावयत्येष सत्त्वेन लोकान् वै लोकभावनः लीलावतारानुरतो देवतिर्यन्नरादिषु इति श्रीमद्भागवते महापुराणे प्रथमस्कन्धे नैमिषीयोपाख्याने द्वितीयोऽध्यायः।